देवी नारायणीयं दशकं 40। आद्येति विद्येति च कथ्यते याचोदयद्बुद्धिमुपासकस्य ध्यायामितामेव सदापि सर्वचैतन्यरूपां भवमोचनीं त्वाम्। प्रतिष्ठतान्तःकरणेस्तु वाग्मे वदामि सत्यं न वदामि असत्यं। सत्योक्तिरेणं परिपातु मां मे श्रुतं च मा विस्मृति मे तु मातः। तेजस्वि मेदितमजस्रमस्तु मा परद्वेषमतिश्च देवी। करोमि वीर्याणि समं सुहृद्भिः विद्या परा सावतु मां प्रमादात्। त्वं रक्ष मे प्राणशरीरकर्मण्यानेन्द्रियान्तःकरणानि देवी। भवन्तु धर्मा मयि वैदिकास्ते निराकृतिर्मास्तु मितकृपार्द्रे। यत् श्रूयते यत् खलु दृश्यते च तदस्तु भद्रं सकलं यजत् मे। त्वां संस्तुवन्नस्तसमस्तरोग आयुष्शिवे देवहितं नयानि। अविघ्नमायात्विक विश्वतो मे ज्ञानं प्रसन्ना मम बुद्धिरस्तु। नावेव सिन्धुं दुरितं समस्तं त्वच्चेवयैवाति तरामि देवी। ऊर्वारुकं बन्धनतो यथैव तथैव मुच्येय च कर्मपाशात्। त्वां त्र्यम्बकां कीर्तिमतीं यजेय सन्मार्गतो मां नय विश्वमातः। क्षीणायुषो मृत्युगतान् स्वशक्त्या दीर्घायुषो वीतभयान् करोषि। सङ्गच्छतः संवदतश्च सर्वान् परोपकारैकरतान् कुरुष्व। मर्त्यो ह्यहं बालिशबुद्धिरेव धर्मानभिज्ञ अपि अपराधकृच्च। हा दुर्लभं मे कपिहस्तपुष्पसुमाल्यव शीर्णमिदं नृजन्म। यथा पतावारि यथा च गौस्वं वत्सं तथा धावतु मामनस्ते। विश्वानि पापानि विनश्य मे यद् भद्रं शिवे देहि तदार्तिहन्त्रीं। बहुक्तिभिः किं विदितस्त्वयाहं पुत्रशिशुस्तेन च वेद्मि किञ्चित्। आगच्छ पश्यामि मुखारविन्दं पदाम्बुजाभ्यां सततं नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय।